We request you all to be seated in a space of silence, deep completion, and authentic listening. Being in the same space, please repeat the mantras of the Sri Rudram with integrity and authenticity as loud as possible from your navel center. शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असत् अध्यवोच दधिवक्ता प्रथमो दैव्योभिषक अहीगिश्च सर्वान् जम्भयन्त सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागुं रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो अवैशागुं हेडयीमहे असौयो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् अदृशन् उदहार्यः शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असत् अध्यवोच दधिवक्ता प्रथमो दैव्यो भिषक् अहीगिश्च सर्वान् जम्भयन्त सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुस्सु मंगलः ये चेमागं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो अवैशागं हेडयीमहे असौयो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन् वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असते अध्यवोच दधिवक्ता प्रथमो दैव्योभिषक् अहीगिश्च सर्वान् जम्भयन्त सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत
बभ्रुस्सु मंगलः ये चेमागम रुद्रा अभितो दिक्षुश्रिताः सहस्रशो अवैशागम हेडयीमहे असौयो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन् नुदहार्यः शिवेन वचसा त्वागिरिशाच्छ वदामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असत् अध्यवोच दधिवक्ता प्रथमो दैव्योभिषक अहीगिश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौयस्ताम्रो अरुणवुत बभ्रुस्सु मंगलः ये चेमागं रुद्राम् अभितो दिक्षु श्रिताः सहस्रशो वैशागं हेडयीमहे असौयो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन् नुदहार्यः शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगं सुमना असते अध्यवोच दधिवक्ता प्रथमो दैव्यो भिषके अहीगिश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौयस्ताम्रो अरुणवुत बभ्रुस्सु मंगलः I'll move to the Kalpataru process. All the participants who came for Kalpataru Darshan here in Varanasi, Anandavana and all over the world, please pick up paper and pen. Pen down one desire you want to cause as reality and all the doubts, fears, incompletions you have around that thought. Today we are having Kalpataru Darshan in Los Angeles. Whoever has gathered in Los Angeles for Kalpataru Darshan, I welcome all of you. We will be having Darshan in Los Angeles today. Please pen down one thought you want to cause as reality and all the doubts, fears, incompletions you have around that thought. Close your eyes.
complete with all the incompletions, doubts, fears you have, and drop them. Hold the space for what you want to create as reality. If you want health, see you are already healthy. If you want wealth, see you are already wealthy. Hold the space for what you want to cause as reality. Namah Shivaya.